नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः सांख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 140तम श्लोकः अहमत्र पठामि। येषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। अथ श्लोकस्य अस्य पदच्छेदः। येषा ते अभिहिता सांख्ये बुद्धिः योगे तु इमां शृणु बुद्ध्या युक्तः यया पार्थ कर्मबन्धं प्रहास्यसि। अथ श्लोकस्य अस्य अन्वयः अपि भवन्तः शृण्वन्तु। हे पार्थ, ये अभिहिता येषा सांख्ये बुद्धिः यया बुद्ध्या युक्तः कर्मबन्धं प्रहास्यसि तां योगेदु इमां शृणु। अतः श्लोकस्य सारांशः। भो अर्जुन, इतः परं मया त्वम् उपदिष्टं ज्ञानं परमार्थवस्तुविवेकं तत्त्वविचारमेव अस्ति। अथ कर्मयोगविषयसम्बन्धिज्ञानम् अहं ब्रवीमि, तद् त्वं शृणु। अतः परम् अनया बुद्ध्या सहितः त्वं कर्मबन्धम् अपेक्षेत। धन्यवादः।